ओम अस्मद्गुरुभ्यो नमः। श्रीमान् वेंकटनाथार्यः कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तां सदाकृति गुरुभ्यः तद्गुरुभ्यश्च नमो वाकम् अतिमहे वृणीमहे च तत्र अद्यौ दंपती जगदाम्बदी स्वशेषे भूदेनमया स्वीयैः सर्व परिचरैः वितातुं प्रीतम् आत्मानं देवः प्रक्रमदे स्वयं शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्न उपशान्तये। यस्यत्वृत भक्त्राद्याः पार्षद्याः परसदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तम् आश्रये।